ओं श्री महागणाधिपतये नमः। ओं श्री महासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरि ओं। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गला त्रयोत्वं स्मरणात्वं सां सर्वतो जयमङ्गलं। लाभस्तेषां जयस्तेषां कृतस्तेषां पराभव। येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। ओं शुभे शोभनमुहूर्ते आद्यब्रह्मणः द्वितीयवरार्ते श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य नैऋतिप्रदेशे कृष्णाकावेर्योः मध्यप्रदेशे महानन्दीश्वरस्वामी क्षेत्रे महानन्दीश्वरस्वामी सन्निधौ अस्मिन् वर्तमानव्यवहारिकचान्द्रमानेन स्वस्य श्रीविश्वावसुनाम संवत्सरे दक्षिणायने शरदृतौ कार्तीकमासे बहुलपक्षे द्वितीयां ऋतौ शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवङ्गनविशेषमिष्टायाम् अस्मिन् शुभतिथौ श्रीमान् श्रीमतः श्रीमान् गोत्रोद्भवस्य चन्द्रमहर्षिगोत्रोद्भवस्य चरुकु विजयकुमारनामधेयस्य वाणी श्रीनाम्याः वेङ्कटसायिभवन्नामधेयस्य सहकुटुम्बस्य वैलोलगोत्रोद्भवस्य नारायणनामधेयस्य नागमणिनाम्याः नागमल्लयनामधेयस्य नागमल्लेश्वरनाम्याः वेङ्कटेश्वरनामधेयस्य कृष्णवेणिनाम्याः सहकुटुम्बस्य जननीलगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य वेङ्कटपावनिनाम्याः सहकुटुम्बस्य काश्यपसगोत्रोद्भवस्य बालाजीनामधेयस्य दिव्यानाम्याः वेदांशुनामधेयस्य वेकांशनामधेयस्य सहकुटुम्बस्य अनन्तकुलगोत्रोद्भवस्य भूमा कृष्णमूर्तिनामधेयस्य वेङ्कटलक्ष्मणाम्याः सहकुटुम्बस्य हंसपादगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य श्रीदेवीनाम्याः मानसानाम्याः वेङ्कटपुनीतनाम्याः सहकुटुम्बस्य पराशरगोत्रोद्भवस्य अर्जुननामधेयस्य साई श्रीलक्ष्मीनाम्याः श्रेयानाम्याः सहकुटुम्बस्य सनातनब्रह्मर्षिगोत्रोद्भवस्य रमणय्य आचार्यनामधेयस्य सुनीतानाम्याः मानसानाम्याः वेङ्कटेश्वर आचार्यनामधेयस्य सहकुटुम्बस्य पगिडिपालगोत्रोद्भवस्य शिवप्रमीलनाम्याः वेङ्कटकल्याणनामधेयस्य वेङ्कटवैष्णविनाम्याः सहकुटुम्बस्य पूजकुलगोत्रोद्भवस्य वेङ्कटकृष्णाजिनामधेयस्य निश्चलराजेश्वरनाम्याः ऋषिकेशनामधेयस्य सोमेश्वरायनामधेयस्य सहकुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य सुधाकरनामधेयस्य अनुराधानाम्याः सहकुटुम्बस्य पुट्नोलगोत्रोद्भवस्य गङ्गाधरनामधेयस्य नवीनानाम्याः यक्षतरनाम्याः सहकुटुम्बस्य सुपर्णसब्रह्मर्षिगोत्रोद्भवस्य श्रीनिवासाचार्यनामधेयस्य रमादेवीनाम्याः अनिलकुमारनामधेयस्य निखिलकुमारनामधेयस्य सुजातम्मनाम्याः सहकुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य प्रवीणकुमारनामधेयस्य लावण्यलतानाम्याः बालादित्यनामधेयस्य षण्मुखप्रियनाम्याः संजीवरायनामधेयस्य सहकुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य दन्तुसावित्रमनाम्याः सहकुटुम्बस्य शिवगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य नागशान्तिनाम्याः बालमल्लेश्वररावनामधेयस्य कडपसारिकनाम्याः गङ्गरत्नाम्याः सहकुटुम्बस्य मल्लिपुलगोत्रोद्भवस्य साई शिवरामनामधेयस्य नागशिरीशनाम्याः शिवकौशिकनामधेयस्य षण्मुखरुद्रनामधेयस्य चन्द्रशेखरनामधेयस्य नागमल्लेश्वरमनाम्याः सहकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य साई वेङ्कटसिंहनामधेयस्य सहकुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य शान्तकुमारनाम्याः सहकुटुम्बस्य कश्यपगोत्रोद्भवस्य सतीशनामधेयस्य लक्ष्मीश्रुतिनाम्याः सहकुटुम्बस्य विप्पल्लगोत्रोद्भवस्य नागेश्वरनामधेयस्य रत्नकुमारनाम्याः सहकुटुम्बस्य वेणुट्लगोत्रोद्भवस्य नागेश्वरनामधेयस्य पद्मजनाम्याः सहकुटुम्बस्य मैनोलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य कल्याणिनाम्याः सहकुटुम्बस्य विप्पर्लगोत्रोद्भवस्य श्रीनिवासनामधेयस्य भारतीनाम्याः सहकुटुम्बस्य पशुनोलगोत्रोद्भवस्य हादन्तफणीन्द्रनामधेयस्य नीरजनामत्यानाम्याः सहकुटुम्बस्य जनकनोलगोत्रोद्भवस्य कौशिकनामधेयस्य श्रीमानसनाम्याः सहकुटुम्बस्य पडिपालगोत्रोद्भवस्य राममोहन रेड्डिनामधेयस्य सहकुटुम्बस्य शङ्कुपालगोत्रोद्भवस्य पार्वतीमोहन्नामधेयस्य सहकुटुम्बस्य निरल्लगोत्रोद्भवस्य कृष्णानामधेयस्य सरस्वतीनाम्याः सहकुटुम्बस्य बोयिनगोत्रोद्भवस्य श्रीनिवासयादवनामधेयस्य पद्मदुर्गनाम्याः हरिकृष्णनामधेयस्य साईकृष्णनामधेयस्य सहकुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य रामोनामधेयस्य श्रीधरणीनाम्याः लोक्षतानाम्याः जाशिकनाम्याः लक्ष्मणनामधेयस्य सहकुटुम्बस्य चट्लबालगोत्रोद्भवस्य वेङ्कटरमणनामधेयस्य राजेश्वरमनाम्याः स्वामीनामधेयस्य सहकुटुम्बस्य
पुलिगोलगोत्रोद्भवस्य मल्लेश्वरिनामधेयस्य सुब्बायम्मनामत्याः नरेन्द्ररिनामधेयस्य दीप्तिरिनाम्याः उन्नविरिनाम्याः उमादेवीनाम्याः सह कुटुम्बस्य नगुल्लगोत्रोद्भवस्य सायिमनीश्वरिनामधेयस्य श्रीदेवीनाम्याः श्रीमेघनाम्याः सह कुटुम्बस्य कौन्निरसगोत्रोद्भवस्य वेङ्कटेश्वर हेमनलिनीनामत्याः अपरातनाम्याः प्रतापवीररामनामधेयस्य अपूर्वनाम्याः सह कुटुम्बस्य शिरसालगोत्रोद्भवस्य कृष्णमोहननामधेयस्य श्रीदेवीनाम्याः साईशंकरनामधेयस्य विमलादित्यनामधेयस्य सह कुटुम्बस्य मृदुलगोत्रोद्भवस्य वेङ्कटनारायणनामधेयस्य आदिलक्ष्मीनाम्याः वैष्णवीनाम्याः चेन्नमनाम्याः सह कुटुम्बस्य चन्द्रासुगोत्रोद्भवस्य गोपालनामधेयस्य शुभश्रीनाम्याः सह कुटुम्बस्य मिशिनिगोत्रोद्भवस्य नागपुल्लयनामधेयस्य वनोदम्मनाम्याः हेमन्तनामधेयस्य प्रशान्तनामधेयस्य सह कुटुम्बस्य भारद्वाजगोत्रोद्भवस्य कल्याणचक्रवर्तिनामधेयस्य शारदानाम्याः श्रीकौमुदिनाम्याः श्रीकैरविनाम्याः सह कुटुम्बस्य उत्कलगोत्रोद्भवस्य वेङ्कटनागेश्वरिनामधेयस्य सह कुटुम्बस्य बलिषट्लगोत्रोद्भवस्य रमेशबाबुनामधेयस्य नरसवानिनाम्याः धीरजनामधेयस्य साईलक्ष्मीनाम्याः सह कुटुम्बस्य हरितसगोत्रोद्भवस्य बालकृष्णनामधेयस्य पद्मावतिनाम्याः सह कुटुम्बस्य पुनगशिलगोत्रोद्भवस्य गिरिजम्मनाम्याः मनोहरनामधेयस्य लक्ष्मीनाम्याः लक्ष्मी प्रसन्ना नाम्याः लावण्यनाम्याः सह कुटुम्बस्य कौशिकगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य वेङ्कटदिव्यानाम्याः रघुनाथरावनामधेयस्य जयशिरीशनाम्याः वेङ्कटरामय्य पेद्दवेङ्कटरामय्यनामधेयस्य लक्ष्मीदेवीनाम्याः सह कुटुम्बस्य चिलकनूलगोत्रोद्भवस्य विजेन्द्ररेड्डिनामधेयस्य सह कुटुम्बस्य भारद्वाजगोत्रोद्भवस्य जहरलालबाबुनामधेयस्य जयप्रदनाम्याः धनलक्ष्मीनाम्याः सह कुटुम्बस्य नामालगोत्रोद्भवस्य रामसुब्बारेड्डिनामधेयस्य नागलक्ष्मणाम्याः राघवेन्द्रनामधेयस्य सह कुटुम्बस्य शनगपूलगोत्रोद्भवस्य नन्द्यालबाबुनामधेयस्य सह कुटुम्बस्य पराशरगोत्रोद्भवस्य वेङ्कटरमणय्यनामधेयस्य नागराजुनामधेयस्य सह कुटुम्बस्य पुट्नोलगोत्रोद्भवस्य शीलं साई शिवारेड्डिनामधेयस्य गंगादेवीनामधेयस्य सरस्वतीनाम्याः साम्बशिवारेड्डिनामधेयस्य भवेशरेड्डिनामधेयस्य वेङ्कटधरणीनाम्याः गणेशरेड्डिनामधेयस्य चैतन्यनामधेयस्य यशवन्तरेड्डिनामधेयस्य सह कुटुम्बस्य नन्दिगोत्रोद्भवस्य रामिरेड्डिनामधेयस्य लक्ष्मीनरसम्मनाम्याः गङ्गिरेड्डिनामधेयस्य अर्चननाम्याः यशवन्तरेड्डिनामधेयस्य कीर्तिरेड्डिनाम्याः चिन्नमनाम्याः सह कुटुम्बस्य शकुनालगोत्रोद्भवस्य लक्ष्मीमोहनरेड्डिनामधेयस्य गङ्गाभवानीनाम्याः अरुणसायिनामधेयस्य गणेशरेड्डिनामधेयस्य साईगिरीशरेड्डिनामधेयस्य चरणसायिरेड्डिनामधेयस्य वेङ्कटलक्ष्मणाम्याः सह कुटुम्बस्य भारद्वाजगोत्रोद्भवस्य अनिलनामधेयस्य श्रीदेवीनाम्याः आद्यानाम्याः अनुषनामधेयस्य हेमनलिनी हेममालिनीनाम्याः सह कुटुम्बस्य हरितसगोत्रोद्भवस्य वेङ्कटरामसुरेशनामधेयस्य कामेश्वरनाम्याः रामलक्ष्मीनाम्याः अखिलानाम्याः अभिनवनामधेयस्य सह कुटुम्बस्य कोडदलगोत्रोद्भवस्य महेश्वरेड्डिनामधेयस्य उमानाम्याः प्रदीपकुमारेड्डिनामधेयस्य ममतानाम्याः जाह्नवीनाम्याः जयदीपरेड्डिनामधेयस्य सह कुटुम्बस्य मण्डलपुरिगोत्रोद्भवस्य गिरिनाथनामधेयस्य अनुषालित्विक्नाम्याः सह कुटुम्बस्य सनातन ब्रह्मर्षिगोत्रोद्भवस्य श्रीनिवासुल आचार्यनामधेयस्य लीलावतीनाम्याः ऐश्वर्यनाम्याः कार्तिकविजयनामधेयस्य सह कुटुम्बस्य आर्यगोत्रोद्भवस्य नागस्वामिनामधेयस्य नागमनिनाम्याः चाणुक्यनागनामधेयस्य महेश्वरनाम्याः सह कुटुम्बस्य पौर्चकुलगोत्रोद्भवस्य साम्बशिवरावनामधेयस्य राजराजेश्वरनाम्याः सह कुटुम्बस्य पडगवेणिगोत्रोद्भवस्य जमालयनामधेयस्य रमणम्मनाम्याः सह कुटुम्बस्य नगोलगोत्रोद्भवस्य चन्नारेड्डिनामधेयस्य परिणितारेड्डिनाम्याः गगनरेड्डिनाम्याः श्रेयारेड्डिनाम्याः सह कुटुम्बस्य पगिडिपालगोत्रोद्भवस्य तिरुमलेशनामधेयस्य प्रशान्तिनाम्याः लास्यानाम्याः आरुषनामधेयस्य सह कुटुम्बस्य शिवगोत्रोद्भवस्य सुरेशनामधेयस्य सवितानाम्याः ज्ञानविनाम्याः प्रगतिनाम्याः सह कुटुम्बस्य पेपल्लिगोत्रोद्भवस्य प्रभाकरेड्डिनामधेयस्य शिरीशनाम्याः राहुलनामधेयस्य साई राहुल साईनाथरेड्डिनामधेयस्य सह कुटुम्बस्य मुडिनोलगोत्रोद्भवस्य जनार्दननायुडुनामधेयस्य सह कुटुम्बस्य नानोलगोत्रोद्भवस्य कुप्पुल शिवनागिरेड्डिनामधेयस्य कुप्पुल प्रमीलारेड्डिनाम्याः नागेन्द्ररेड्डिनामधेयस्य हिमजानाम्याः नागत्रिशूलरेड्डिनामधेयस्य सह कुटुम्बस्य कुक्कुटगोत्रोद्भवस्य नागिरेड्डिनामधेयस्य कवितानाम्याः इत्रिकनाम्याः चिन्मयीनाम्याः सह कुटुम्बस्य कोणपालगोत्रोद्भवस्य विजयसागरेड्डिनामधेयस्य स्वप्नानाम्याः धान्यानाम्याः
विजय श्लोकरेड्नामधेयस्य सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य श्रीकान्तनामधेयस्य दीपिकानाम्याः श्रीहर्षनामधेयस्य श्रीवल्लीनाम्याः सहकुटुम्बस्य काश्यपसगोत्रोद्भवस्य वेङ्कट श्रीनिवासनामधेयस्य हेममालिनाम्याः सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य लक्ष्मीज्ञानप्रसादरावनामधेयस्य स्वराज्यलक्ष्मीनाम्याः कार्तिकनामधेयस्य सहकुटुम्बस्य हरितसगोत्रोद्भवस्य रविराजनामधेयस्य स्मृतिनाम्याः विहारनामधेयस्य सहकुटुम्बस्य कौशिकसगोत्रोद्भवस्य हरिहर प्रसाद नामधेयस्य उषारनामत्याः श्री पूजितनाम्याः प्रणीत कुमार नामधेयस्य सहकुटुम्बस्य पुण्यमहर्षिगोत्रोद्भवस्य सत्यनारायणनामधेयस्य कलावतीनामधेयस्य सुमन्नामधेयस्य इशिता नाम्याः श्रीडिकनाम्याः श्रीलेखानाम्याः सहकुटुम्बस्य सत्यकर्मऋषिगोत्रोद्भवस्य श्रीमती रामचंद्रम नामधेयस्य सहकुटुम्बस्य पुण्यमहर्षिगोत्रोद्भवस्य रमेश नामधेयस्य अन्नपूर्णनाम्याः राहुल विवेक नामधेयस्य सहकुटुम्बस्य निश्चितऋषिगोत्रोद्भवस्य सुरेश नामधेयस्य अनुषा नामधेयस्य नैमिष्णानाम्याः भावेश नामधेयस्य श्रीनिवास नामधेयस्य तन्वी नाम्याः वैणवी नाम्याः निहान्वी नाम्याः शकुन्तलनाम्याः सहकुटुम्बस्य सोल्लगोत्रोद्भवस्य वेङ्कटसुब्रह्मण्येश्वरराव नामधेयस्य वेङ्कटनाग अरुणश्रीनाम्याः कार्तिक नामधेयस्य महिता नाम्याः कौशिक नामधेयस्य काव्या नाम्याः काश्यप नामधेयस्य रवली नाम्याः सहकुटुम्बस्य मुदनलगोत्रोद्भवस्य राम पुल्लारेड्डी नामधेयस्य रामेश्वर नाम्याः साई चैतन्यरेड्डी नामधेयस्य सहकुटुम्बस्य पसडोलगोत्रोद्भवस्य यर्रि वेफर नामधेयस्य सुवर्णनाम्याः मिथुजीवी नामधेयस्य शिवकुमारेड्डी नामधेयस्य निखिलेश्वर नामधेयस्य सहकुटुम्बस्य काशीगोत्रोद्भवस्य बालय्य नामधेयस्य वेङ्कटलक्ष्मीनाम्याः अनन्यनाम्याः पूजिता नाम्याः सुशान्त नामधेयस्य सहकुटुम्बस्य सेगल्लगोत्रोद्भवस्य अनिलकुमारेड्डी नामधेयस्य सहकुटुम्बस्य चरुकुगोत्रोद्भवस्य श्रीनिवासरेड्डी नामधेयस्य कुमारी नाम्याः रविकिरण रेड्डी नामधेयस्य वन्दना नाम्याः वेङ्कटलक्ष्मण नामधेयस्य सहकुटुम्बस्य मदनपालगोत्रोद्भवस्य नारायण रेड्डी नामधेयस्य महालक्ष्मीनाम्याः शिवमोहन रेड्डी नामधेयस्य उषाश्रीनाम्याः सहकुटुम्बस्य मेडिपण्डगोत्रोद्भवस्य दिनेश कुमार रेड्डी नामधेयस्य नंदिनी देवी नाम्याः सहकुटुम्बस्य वसन्तितनुकुलगोत्रोद्भवस्य वेङ्कटकोण्डारेड्डी नामधेयस्य राजेश्वरनाम्याः सुनीन्द्र नामधेयस्य लक्ष्मीदेवमनाम्याः इंदिरमनाम्याः सहकुटुम्बस्य वादम गोत्रोद्भवस्य श्रीनिवासनामधेयस्य अरुणमनाम्याः वासवी नाम्याः शिवराममोहन नामधेयस्य सोमेश्वरनाम्याः सहकुटुम्बस्य काशीमण्डलगोत्रोद्भवस्य मधुगौड नामधेयस्य नरेश गौड नामधेयस्य विजयलक्ष्मीनाम्याः सुब्बदिलीप गौड नामधेयस्य श्वेतभार्गवनाम्याः सुरेश गौड नामधेयस्य लक्ष्मीदेवी नाम्याः कौसल्यादेवी नाम्याः शिवगौड नामधेयस्य सहकुटुम्बस्य मासान्तकुलगोत्रोद्भवस्य रामलिंगमय्य नामधेयस्य सुनीता नाम्याः मेघना नाम्याः कृष्णमूर्ति नामधेयस्य लक्ष्मीदेवी नाम्याः सत्यनारायण नामधेयस्य शरच्चंद्र नामधेयस्य सावित्रमनाम्याः सहकुटुम्बस्य शान्तऋषिगोत्रोद्भवस्य मधुसूदन राव नामधेयस्य सुनीताबाई नाम्याः दिनेश नामधेयस्य नितेश नामधेयस्य सुनीताबाई नाम्याः सहकुटुम्बस्य बलिशट्लगोत्रोद्भवस्य इंदिरमनाम्याः सुरेश बाबू नामधेयस्य सहकुटुम्बस्य सूर्यकुलगोत्रोद्भवस्य अमरेश नामधेयस्य शिवसन्तोषि नाम्याः कार्तिकेय नामधेयस्य अनन्य जय नामधेयस्य अमृत जय नाम्याः सहकुटुम्बस्य उभयमन्यकुलगोत्रोद्भवस्य सुब्ब हरिनाथ नामधेयस्य उमा पार्वती नाम्याः रामाञ्जनेय नामधेयस्य रम्या नाम्याः सुब्रह्मण्यं नामधेयस्य अनुषा नाम्याः सहकुटुम्बस्य सुन्दरगोत्रोद्भवस्य राधाकृष्ण नामधेयस्य अरुणा नाम्याः भुवनेन्द्र चौधरी नामधेयस्य सहकुटुम्बस्य पालाकुगोत्रोद्भवस्य कोण्डय्य नामधेयस्य नागरत्नमनाम्याः शिवप्रसाद नामधेयस्य पद्मावती नाम्याः तुलसी प्रदीप नाम्याः रागप्रणवी नाम्याः हनीश नामधेयस्य सहकुटुम्बस्य वेन्नेकुलगोत्रोद्भवस्य गुंता रामसुब्बमनाम्याः सत्यनारायण नामधेयस्य निर्मलमनाम्याः वेङ्कटपणीन्द्र नामधेयस्य नागज्योत्स्ना नाम्याः वेङ्कटसुरेन्द्र नामधेयस्य अप्पलराव नामधेयस्य सहकुटुम्बस्य तिरुमलगोत्रोद्भवस्य रविकुमार नामधेयस्य रमादेवी नाम्याः महेश नामधेयस्य साहिती नाम्याः सहकुटुम्बस्य जम्मिशेट्टिगोत्रोद्भवस्य नरेश नामधेयस्य जयश्री नाम्याः अनन्य नामधेयस्य जयनन्दन नामधेयस्य सहकुटुम्बस्य कामिर्लगोत्रोद्भवस्य गंगाधर नामधेयस्य वेङ्कटलक्ष्मी नाम्याः हेमंत नामधेयस्य रश्मिक नाम्याः सहकुटुम्बस्य
विष्णुगोत्रोद्भवस्य आञ्जनेयनामधेयस्य लक्ष्मीदेवीनाम्याः चन्दनप्रियनामधेयस्य हेमन्तनामधेयस्य सहकुटुम्बस्य रामानुजगोत्रोद्भवस्य नरसिंहरावनामधेयस्य गायत्रीनाम्याः चिन्मयीनाम्याः सुमित्रनाम्याः जयलक्ष्मीनाम्याः सहकुटुम्बस्य मागेडुगोत्रोद्भवस्य तिरुपाल रेड्डिनामधेयस्य सौजन्यनाम्याः साई सात्विक रेड्डिनामधेयस्य मोषितनामधेयस्य सहकुटुम्बस्य रङ्गेलिगोत्रोद्भवस्य श्रीनिवासनामधेयस्य विनीलनामत्याः साई श्रीनिजनाम्याः भार्गवदत्तनामधेयस्य श्रीराम नामधेयस्य सहकुटुम्बस्य कोण्डमल्लगोत्रोद्भवस्य देवेन्द्रकुमारनामधेयस्य श्रीवल्लिनाम्याः मणिमया देवश्रीनाम्याः जयदेवनामधेयस्य ओबुलेशनामधेयस्य पार्वतीनाम्याः श्रीचन्द्रिकनाम्याः अगर्भतीनाम्याः सहकुटुम्बस्य गोरिण्टाकुलगोत्रोद्भवस्य श्रीनिवासरेड्डिनामधेयस्य पूर्णिमरेड्डिनाम्याः दिव्यांशरेड्डिनामधेयस्य सहकुटुम्बस्य धर्मगोत्रोद्भवस्य तिम्मप्पनामधेयस्य सुजितानाम्याः तनुजनामधेयस्य ज्ञानेश्वरनाम्याः वरुणसायिनामधेयस्य लक्ष्मीदेवीनाम्याः वीरेशनामधेयस्य सहकुटुम्बस्य कोटगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य यशोदा नाम्याः हेमचन्द्रनामधेयस्य देवी श्रीवल्लिनाम्याः तनुश्चन्द्रनामधेयस्य हेमन्तकुमारनामधेयस्य राजेश्वरनाम्याः ठाकुरनामधेयस्य षण्मुखनाम्याः तुलसीरायनामधेयस्य कार्तिकेयनामधेयस्य सरोजम्मनाम्याः सहकुटुम्बस्य सिद्धयगोत्रोद्भवस्य दस्तगिरनामधेयस्य उषेणनामत्याः सायितेजनामधेयस्य सोहिलनामधेयस्य सिद्धोनामधेयस्य काशींनामधेयस्य दस्तगिरम्मनाम्याः सहकुटुम्बस्य मन्यं गोत्रोद्भवस्य अल्लूरय्यनामधेयस्य वेङ्कटलक्ष्मीनाम्याः महेश गौडनामधेयस्य सुजनानाम्याः मल्लिकार्जुननामधेयस्य सहकुटुम्बस्य जगद्रक्षगोत्रोद्भवस्य सत्यनारायण आचार्यनामधेयस्य चन्द्रवतम्मानाम्याः नरेन्द्र आचार्यनामधेयस्य चरितानाम्याः चैतन्यनामधेयस्य श्रीशान्तनामधेयस्य शिवय्य आचार्यनामधेयस्य कल्याणनाम्याः भवितानाम्याः त्रिपुरानाम्याः सहकुटुम्बस्य काशीगोत्रोद्भवस्य सोमसुन्दरं नामधेयस्य कलावतीनाम्याः चैतन्यमदन कुमारनामधेयस्य वनजानाम्याः सहकुटुम्बस्य पराशरगोत्रोद्भवस्य गीता कार्तिककुमारनामधेयस्य सहकुटुम्बस्य आरुकुलगोत्रोद्भवस्य शिवकुमारनाम्याः दुर्गा मल्लिकार्जुनरेड्डिनामधेयस्य माधवीनाम्याः धनञ्जयरेड्डिनामधेयस्य सहकुटुम्बस्य श्रीरामगोत्रोद्भवस्य शिवशङ्करनामधेयस्य माधवीनाम्याः वरलक्ष्मीदेवीनाम्याः चन्द्रशेखरनामधेयस्य सहकुटुम्बस्य शिवगोत्रोद्भवस्य रामचन्द्रदीप्तिनामधेयस्य भरद्वाजनामधेयस्य धनुष्नामधेयस्य सहकुटुम्बस्य कश्यपगोत्रोद्भवस्य वेङ्कटसुधन्कुमारनामधेयस्य इंदुमतीनाम्याः षण्मुखानाम्याः सहकुटुम्बस्य यलिशेट्लगोत्रोद्भवस्य सुरेशकुमारनामधेयस्य भारतीदेवीनाम्याः वरुणकुमारनामधेयस्य सहकुटुम्बस्य काशीलऋषिगोत्रोद्भवस्य सुमलतनाम्याः मानस अक्षतनाम्याः साई शशाङ्कनामधेयस्य सहकुटुम्बस्य वेल्पुलगोत्रोद्भवस्य जगदीश्वरेड्डिनामधेयस्य सिन्धुजनाम्याः सहकुटुम्बस्य पौष्यकुलगोत्रोद्भवस्य गिरिकुमारनामधेयस्य लक्ष्मीदेवीनाम्याः सहकुटुम्बस्य कौण्डिन्यसगोत्रोद्भवस्य सूर्यनारायणमूर्तिनामधेयस्य लक्ष्मी प्रसन्नाम्याः सहकुटुम्बस्य परङ्कुशगोत्रोद्भवस्य वेङ्कटेश्वरराव नामधेयस्य मारुति वेङ्कटेश्वरराव नामधेयस्य वासवीनाम्याः सहकुटुम्बस्य परङ्कुशगोत्रोद्भवस्य गजलक्ष्मीनाम्याः सहकुटुम्बस्य वार्धुलसगोत्रोद्भवस्य गान्धी महापार्वतीनाम्याः ईश्वरशर्मनामधेयस्य सहकुटुम्बस्य वामनपालगोत्रोद्भवस्य अनिलकुमाररेड्डिनामधेयस्य प्रियाङ्कानाम्याः सहकुटुम्बस्य मुनिमण्डलगोत्रोद्भवस्य जगदीश्वरेड्डिनामधेयस्य श्रीलतनाम्याः सहकुटुम्बस्य यनकुलगोत्रोद्भवस्य साईबाबानामधेयस्य ललितानाम्याः सहकुटुम्बस्य पेनुमालगोत्रोद्भवस्य कोदण्डरामिरेड्डिनामधेयस्य श्रीलेखारेड्डिनाम्याः सहकुटुम्बस्य नागेश्वरगोत्रोद्भवस्य अमरनाथनामधेयस्य पावनिनाम्याः सहकुटुम्बस्य बोडिदुलगोत्रोद्भवस्य अनिलकुमाररेड्डिनामधेयस्य हरिषानाम्याः सहकुटुम्बस्य नल्लकम्बलिगोत्रोद्भवस्य साई प्रतापरेड्डिनामधेयस्य मौन अमृतनाम्याः सहकुटुम्बस्य कलगुर्लगोत्रोद्भवस्य केशवरेड्डिनामधेयस्य भाग्यलक्ष्मीनाम्याः सहकुटुम्बस्य नल्लकम्बलिगोत्रोद्भवस्य हर्षवर्धन रेड्डिनामधेयस्य साई अर्चितरेड्डिनाम्याः सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य वेङ्कटरागिष्नामधेयस्य प्रशान्तिनाम्याः लक्ष्मीसंहितनाम्याः वेङ्कट अनिरुद्धनामधेयस्य सहकुटुम्बस्य पल्लविलगोत्रोद्भवस्य नागेश्वरेड्डिनामधेयस्य उमादेवीनाम्याः सिद्धार्थरेड्डिनामधेयस्य नागलक्ष्मणनामधेयस्य सहकुटुम्बस्य बरिषड्गोत्रोद्भवस्य माणिक्यरावनामधेयस्य सन्तोषकुमारिनाम्याः वेङ्कटप्रेमसायिनामधेयस्य वेङ्कटकृष्णसायिनामधेयस्य साईबाबा नाम सहकुटुम्बस्य
वृषभालगोत्रोद्भवस्य वेङ्कटस्वामिनामधेयस्य जयलक्ष्मीनाम्याः वेङ्कटसुरेशनामधेयस्य लक्ष्मीनाम्याः उदयकुमारनामधेयस्य हिमबिन्दुनाम्याः रमाकान्तनामधेयस्य कार्तीकनाम्याः सात्विकनामधेयस्य स्नेहरत्नाम्याः युवशङ्करनामधेयस्य सावेदन्नामधेयस्य सहकुटुम्बस्य आत्रेय ब्रह्मर्षिगोत्रोद्भवस्य यलमन्दाचार्यनामधेयस्य कोटेश्वरमनाम्याः गोवर्धन आचार्यनामधेयस्य आञ्जनेय आचार्यनामधेयस्य सहकुटुम्बस्य काशी गोत्रोद्भवस्य नरेश नामधेयस्य जयलक्ष्मी नामधेयस्य भानुतेजनामधेयस्य महत नामधेयस्य वासवी नाम्याः सहकुटुम्बस्य गुरुगुणोलगोत्रोद्भवस्य वेङ्कटसुब्रह्मण्याञ्जलिनाम्याः सञ्जुनामधेयस्य किशोरनामधेयस्य दुर्गाञ्जलिनाम्याः सञ्जीवदीक्षितनामधेयस्य सहकुटुम्बस्य यल्वालगोत्रोद्भवस्य वेङ्कटरमणारेड्डिनामधेयस्य विजयलक्ष्मीनाम्याः श्रीराजशेखररेड्डिनामधेयस्य श्रीरथनाम्याः कार्तिकेयरेड्डिनामधेयस्य पर्णिकनाम्याः सहकुटुम्बस्य वेम्पालाकुगोत्रोद्भवस्य नरसिंहारेड्डिनामधेयस्य नागलक्ष्मीदेवीनाम्याः महेश्वररेड्डिनामधेयस्य सुनीतानाम्याः कार्तिकेयरेड्डिनामधेयस्य जितेश्वरनाम्याः बाबुरेड्डिनामधेयस्य भारतीनाम्याः सहकुटुम्बस्य पद्मशट्टगोत्रोद्भवस्य बालयनामधेयस्य लक्ष्मीदेवमनाम्याः सम्पत्कुमारनामधेयस्य सहकुटुम्बस्य वरनोलगोत्रोद्भवस्य राजशेखररेड्डिनामधेयस्य करुणानाम्याः जश्वन्तरेड्डिनामधेयस्य सुदीपीनाम्याः सहकुटुम्बस्य मिशन् गोत्रोद्भवस्य वेङ्कटरमणनामधेयस्य राजेश्वरनाम्याः योगेश्वर आचार्यनामधेयस्य सहकुटुम्बस्य मरिजलगोत्रोद्भवस्य वेङ्कटरेड्डिनामधेयस्य विजयलक्ष्मीनाम्याः हर्षवर्धनरेड्डिनामधेयस्य सरस्वतीनाम्याः दिनेशरेड्डिनामधेयस्य अक्षतरेड्डिनामधेयस्य लक्ष्मीध्रुवितनाम्याः सहकुटुम्बस्य सिद्धयगोत्रोद्भवस्य मौलालिनामधेयस्य अमीना बाबन्नामधेयस्य गौष्नामधेयस्य जमाल् भाषानामधेयस्य सहकुटुम्बस्य वदुलसगोत्रोद्भवस्य रघुसुब्रह्मण्यं नामधेयस्य अर्चननाम्याः वैशालिनाम्याः सहकुटुम्बस्य विष्णुगोत्रोद्भवस्य गायत्रीनाम्याः रविनामधेयस्य सुचितानाम्याः दीपकनामधेयस्य मेघरनाम्याः सहकुटुम्बस्य चट्लपारिगोत्रोद्भवस्य अशोकनामधेयस्य लक्ष्मीनाम्याः हर्षवर्धननामधेयस्य यशस्विनाम्याः सहकुटुम्बस्य नल्लकैलिगोत्रोद्भवस्य पेद्दारेड्डिनामधेयस्य रमादेवीनाम्याः सहकुटुम्बस्य मावङ्कुलगोत्रोद्भवस्य नागेन्द्रनाथरेड्डिनामधेयस्य विजयलक्ष्मीनाम्याः रतीशरेड्डिनामधेयस्य सोहितरेड्डिनामधेयस्य दुर्गाप्रसादरेड्डिनामधेयस्य श्रीदेवीनाम्याः शिवानिनाम्याः स्नेहानाम्याः भवानीनाम्याः वेङ्कटलक्ष्मणनामधेयस्य सहकुटुम्बस्य शिवनन्दलगोत्रोद्भवस्य क्रांतिकुमार यादव नामधेयस्य नागवन्नाम्याः अनुज्ञा यादव नामधेयस्य सिद्धार्थमारुति नामधेयस्य रङ्गमनाम्याः सहकुटुम्बस्य शेट्टिगोत्रोद्भवस्य पुल्लय्य नामधेयस्य संजमनाम्याः वेङ्कटरमणप्रसादनामधेयस्य बालाजी नामधेयस्य लक्ष्मीदेवीनाम्याः सहकुटुम्बस्य परिटाकुलगोत्रोद्भवस्य पाण्डुरङ्गराव नामधेयस्य सुधावली नाम्याः सहकुटुम्बस्य परिटाकुलगोत्रोद्भवस्य वेङ्कटसुरेश कुमार नामधेयस्य शिरीषा नाम्याः सहकुटुम्बस्य परिटाकुलगोत्रोद्भवस्य वेङ्कटबालसुब्रह्मण्यं नामधेयस्य ज्वालालक्ष्मी तेजस्विनाम्याः सहकुटुम्बस्य विश्वाकेसरगोत्रोद्भवस्य मधुसूदनराव नामधेयस्य वेङ्कटसुशीलनाम्याः सहकुटुम्बस्य मितिर्यासगोत्रोद्भवस्य गोपाल अश्वन् नामधेयस्य अनुराधनाम्याः सहकुटुम्बस्य नागुलगोत्रोद्भवस्य वीरगोपालराव नामधेयस्य सन्निधिकुमारी नाम्याः सहकुटुम्बस्य मदनकुलगोत्रोद्भवस्य वेङ्कटकुमारस्वामिरेड्डी नामधेयस्य प्रतिभाभारती नाम्याः सहकुटुम्बस्य नागुलगोत्रोद्भवस्य सूर्यवेङ्कटसत्यनारायणमूर्ति नामधेयस्य दुर्गाभवानी नाम्याः सहकुटुम्बस्य बुधनकुलगोत्रोद्भवस्य रघुनरसिंहराव गुप्ता नामधेयस्य वासवी नाम्याः सहकुटुम्बस्य श्रवणकुलगोत्रोद्भवस्य लाल शंकर चौहान नामधेयस्य नंदित चौहान नाम्याः सहकुटुम्बस्य श्रवणकुलगोत्रोद्भवस्य महेन्द्र रेड्डी नामधेयस्य उमारेड्डी नाम्याः सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य आजाद चंद्रशेखर नामधेयस्य सरिता अरुणकुमारी नाम्याः सहकुटुम्बस्य नागुलगोत्रोद्भवस्य राघवेन्द्र मानवेन्द्रनाथराव नामधेयस्य लक्ष्मी नाम्याः सहकुटुम्बस्य तुमपन्नगोत्रोद्भवस्य श्रीगन्धनामधेयस्य रघुनरसिंहराव नामधेयस्य सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य सत्यकुमारी नाम्याः लास्य पुण्यश्रीनाम्याः सहकुटुम्बस्य पालिटगोत्रोद्भवस्य विष्णुवर्धन नामधेयस्य विजयलक्ष्मीनाम्याः नन्दितलक्ष्मीनाम्याः अश्वनरेड्डी नामधेयस्य सहकुटुम्बस्य चरुकोनोलगोत्रोद्भवस्य अमृतमाधुरी नाम्याः वेङ्कटलक्ष्मीनाम्याः सहकुटुम्बस्य यपरट्लगोत्रोद्भवस्य श्रीनिवासरेड्डी नामधेयस्य वरलक्ष्मीनाम्याः सुप्रियनामधेयस्य महिधर नामधेयस्य सहकुटुम्बस्य यपरट्लगोत्रोद्भवस्य रमेश नामधेयस्य रजनीदेवी
नाम्याः साई चैतन्यनामधेयस्य लास्यप्रियनाम्याः सहकुटुम्बस्य धनञ्जयगोत्रोद्भवस्य रामकृष्णराजुनामधेयस्य कल्याणिनाम्याः हर्षवर्धनवर्मनामधेयस्य सुब्बलक्ष्मीनाम्याः पनिसायि सात्विता वर्मनामधेयस्य राजुनामधेयस्य सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य रामकृष्णारेड्डिनामधेयस्य शिरीषा नाम्याः मुरलीकृष्णप्रसादनामधेयस्य पवननामधेयस्य चिन्नारेड्डिनामधेयस्य शिरीषा करीनाम्याः सहकुटुम्बस्य पगिडिपालगोत्रोद्भवस्य वेङ्कटरमणनामधेयस्य सुभद्रह्मनाम्याः कल्याणलक्ष्मीनाम्याः श्रीमितश्रीनाम्याः जश्वितश्रीनाम्याः सहकुटुम्बस्य कोनोलगोत्रोद्भवस्य चन्द्रशेखररेड्डिनामधेयस्य सकितानाम्याः हर्षितरेड्डिनाम्याः श्रीचरणरेड्डिनामधेयस्य सहकुटुम्बस्य पालकोलगोत्रोद्भवस्य कृष्णप्रदीपनामधेयस्य निवेदितनाम्याः विहानिकृष्णनामधेयस्य सहकुटुम्बस्य मुदनोलगोत्रोद्भवस्य वेङ्कुरेड्डिनामधेयस्य यनिमिरेड्डिनामधेयस्य वेङ्कटनागेन्द्ररेड्डिनामधेयस्य नागरामोज्ज्वलनामधेयस्य वेङ्कटसायिहृदेशरेड्डिनामधेयस्य यशस्वीनाम्याः सहकुटुम्बस्य जनकनोलगोत्रोद्भवस्य श्रीनिवासरेड्डिनामधेयस्य जयन्तिनाम्याः नित्यसायिनामधेयस्य दीक्षितरेड्डिनामधेयस्य सुनन्दनाम्याः मनस्विनाम्याः प्रतीकसायिनाम्याः सहकुटुम्बस्य कश्यपगोत्रोद्भवस्य राजप्पनामधेयस्य लक्ष्मीदीपिकनाम्याः धन्यश्रीनाम्याः सहकुटुम्बस्य वातूरुगोत्रोद्भवस्य मोहम्मद्बाबानामधेयस्य महरुन्नीसनामधेयस्य सहकुटुम्बस्य ईशा निहाल गोत्रोद्भवस्य जगन्मोहनगौडनामधेयस्य नविद्गौडनामधेयस्य हेमलतनाम्याः सहकुटुम्बस्य मल्लनगोत्रोद्भवस्य विजयकुमारनामधेयस्य माधवीनाम्याः साई कार्तिकनामधेयस्य दिव्यानिनाम्याः अनन्यनाम्याः मधुरानामधेयस्य सहकुटुम्बस्य अर्धसगोत्रोद्भवस्य रघुनाथकृष्णमोहननामधेयस्य रोहिणीनाम्याः साईराजु आशीषनामधेयस्य साईललितनाम्याः विशेषनामधेयस्य रोहिणीमूर्तिनामधेयस्य सहकुटुम्बस्य गौतमसगोत्रोद्भवस्य लक्ष्मीनारायणशास्त्रीनामधेयस्य नीलिमानाम्याः विभावरनाम्याः श्रीवलिनाम्याः सुभद्रनाम्याः सुवर्चलनाम्याः ईश्वरशिवकार्तिकनामधेयस्य सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य सिद्धेश्वरशर्मनामधेयस्य वनजाक्षिनाम्याः त्रिवेणीनाम्याः ईश्वरनाम्याः सहकुटुम्बस्य कौन्यसगोत्रोद्भवस्य चन्द्रमौलिशर्मनामधेयस्य लक्ष्मीप्रसन्ननाम्याः यशवन्तनामधेयस्य सहकुटुम्बस्य रेचरगोत्रोद्भवस्य नागराजुनामधेयस्य लक्ष्मीनाम्याः काशीवेङ्कटलक्ष्मीनाम्याः लक्ष्मीरामुनामधेयस्य निखितसायिनाम्याः सहकुटुम्बस्य नल्लवारिगोत्रोद्भवस्य बालुडनामधेयस्य प्रभावतीनाम्याः किशोरबाबुनामधेयस्य रविकुमारनामधेयस्य सहकुटुम्बस्य शम्भुशलगोत्रोद्भवस्य प्रह्लादनामधेयस्य सावित्रीनाम्याः रविकुमारनामधेयस्य शिवलक्ष्मीनाम्याः फणीन्द्रसिंहनामधेयस्य युधेशसिंहनामधेयस्य रविकुमारनामधेयस्य सहकुटुम्बस्य पैडिशुक्लगोत्रोद्भवस्य जगन्मोहन राव नामधेयस्य संध्या रानी नाम्याः ग्रीष्मचौधरीनामधेयस्य सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य सुजाता नाम्याः सहकुटुम्बस्य चिलकनोलगोत्रोद्भवस्य वेङ्कटरमणारेड्डिनामधेयस्य मञ्जुलनाम्याः वरुणरेड्डिनामधेयस्य हेमश्रीनाम्याः श्रीवर्षिनाम्याः सहकुटुम्बस्य मरिकुलगोत्रोद्भवस्य श्रीनिवासनामधेयस्य ज्योतिनाम्याः हरिहरकुमारनामधेयस्य हरिगीतामृतनाम्याः हरिगीतामृतवर्षिणीनाम्याः हरिचरितनाम्याः नागमनाम्याः सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य वेङ्कटरमणनामधेयस्य कलाविजनाम्याः वेदहर्षितनाम्याः मोक्षतानाम्याः सहकुटुम्बस्य सम्पङ्गिगोत्रोद्भवस्य रामसुब्बय्यनामधेयस्य रमादेवीनाम्याः नागगौतमीनाम्याः नागसिद्धार्थनामधेयस्य सहकुटुम्बस्य कञ्चर्लगोत्रोद्भवस्य जगन्मोहनराव नामधेयस्य भूलक्ष्मीनाम्याः यशवन्तनामधेयस्य शिरोरत्नमनामधेयस्य सहकुटुम्बस्य मारुट्लगोत्रोद्भवस्य वीरभद्रस्वामिनामधेयस्य तेजस्विनाम्याः शिवरुद्रांशनामधेयस्य निहिरचौधरीनाम्याः सहकुटुम्बस्य भोगमल्लगोत्रोद्भवस्य गोपालनामधेयस्य यल्लम्मनाम्याः रमेशनामधेयस्य सुनीतम्मनाम्याः अञ्जलिनाम्याः मनोहरनायुडुनामधेयस्य महेशनामधेयस्य मन्वितनाम्याः पुलीन्द्रनायुडुनामधेयस्य पेद्दकेशावंनामधेयस्य सहकुटुम्बस्य अर्जुनतरगोत्रोद्भवस्य वेङ्कटलक्ष्मणनाम्याः सुनील जयन्तनामधेयस्य दिनेशकुमारनामधेयस्य सहकुटुम्बस्य सलिपिनोलगोत्रोद्भवस्य गाण्डलमहानन्दिनामधेयस्य ईश्वरमनाम्याः उमामहेश्वरयनामधेयस्य ज्योतिनाम्याः शशाङ्कुनामधेयस्य जयदीपकनामधेयस्य सहकुटुम्बस्य वेन्नकुलगोत्रोद्भवस्य हनुमन्तराव नामधेयस्य वेङ्कटनागश्रीदेवीनाम्याः बद्रीनाथनामधेयस्य कुसुमकुमारनाम्याः मद्दी शरत्कुमारनामधेयस्य सहकुटुम्बस्य
मडुगुलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य नागलक्ष्मीनाम्याः श्रावणकुमारनामधेयस्य लक्ष्मीश्वेतानाम्याः वेदनारायणनामधेयस्य हास्यश्रीनाम्याः सहकुटुम्बस्य बुधनकुलगोत्रोद्भवस्य राजशेखरनामधेयस्य गीताकुमारनाम्याः लक्ष्मीदेवीनामधेयस्य सहकुटुम्बस्य बलिशट्टगोत्रोद्भवस्य सन्तोषकुमारनामधेयस्य शोभाराणीनाम्याः शिवकैलासनामधेयस्य श्रीवलिनाम्याः सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य श्री अनुराधनाम्याः भावननाम्याः मेघनानाम्याः राजेशेखरनामधेयस्य विजयभास्करनामधेयस्य लिपनिसनाम्याः प्रदीनामधेयस्य पुनीतनामधेयस्य पुरुषोत्तमनामधेयस्य हारिकानाम्याः सुब्बारेड्डिनामधेयस्य सहकुटुम्बस्य करिकशिलगोत्रोद्भवस्य बालकेशवनामधेयस्य कुमारिनाम्याः मौनिकानाम्याः गणेशनामधेयस्य सहकुटुम्बस्य जनकुलगोत्रोद्भवस्य लक्ष्मीकान्तनामधेयस्य रामतुलसमनाम्याः जयलक्ष्मीनाम्याः सुरेशनामधेयस्य योगेशनामधेयस्य लक्ष्मीनाम्याः रङ्गस्वामी शिवरन्नरङ्गप्रसादनामधेयस्य मल्लिकानाम्याः मैरानाम्याः नागरङ्गकृष्णतेजस्विनाम्याः सहकुटुम्बस्य पल्लंशेट्टिगोत्रोद्भवस्य काशी ईश्वरयनामधेयस्य श्रीनिवासनामधेयस्य श्रीचरितानाम्याः साई दीक्षाहर्षानाम्याः सुब्रह्मण्यं नामधेयस्य लोहितानाम्याः सहकुटुम्बस्य पालकुलकुलगोत्रोद्भवस्य वेङ्कटसुब्बमनामधेयस्य वेङ्कटराजारेड्डिनामधेयस्य अपर्णानाम्याः प्रणीतरेड्डिनामधेयस्य पल्लवीनाम्याः बालम्मनामधेयस्य सहकुटुम्बस्य सिद्धैगारिगोत्रोद्भवस्य छिन्नमौलालिनामधेयस्य चान्बीनाम्याः मास्वीमित्रनामधेयस्य मौलालिनामधेयस्य उषेणम्मनाम्याः कलिशा कौशिकनामधेयस्य सहकुटुम्बस्य वारदुलगोत्रोद्भवस्य विश्वेश्वरनामधेयस्य वेदवतीनाम्याः गीतामान्विकनाम्याः वीरप्रभाकरनामधेयस्य भगवन् शर्मनामधेयस्य सुप्रजानाम्याः सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य राजगौरीदेवीनाम्याः सोमनाथनामधेयस्य मनोज्ञनाम्याः सहकुटुम्बस्य चिलमगुरुगोत्रोद्भवस्य दस्तगिरनामधेयस्य वायुदानाम्याः हप्सानाम्याः रय्यन्नामधेयस्य सहकुटुम्बस्य पेराकुलगोत्रोद्भवस्य मञ्जुलानाम्याः कीर्तिलतनाम्याः मधुरतनाम्याः ईश्वरनामधेयस्य अजयनामधेयस्य वेङ्कटेशनामधेयस्य चामुण्डेश्वरीनाम्याः सहकुटुम्बस्य मुष्टिगोलगोत्रोद्भवस्य विद्यासागरप्रसादरेड्डिनामधेयस्य अनुराधनाम्याः वेङ्कटसायिनामधेयस्य तरुणरेड्डिनामधेयस्य वेङ्कटसाहित्यनाम्याः सहकुटुम्बस्य आसूरिगोत्रोद्भवस्य रङ्गपार्थुरनामधेयस्य वेङ्कटयशोधनामधेयस्य रङ्गमोहितनामधेयस्य त्रिपदमनाम्याः सहकुटुम्बस्य नारकोलगोत्रोद्भवस्य मोहन रेड्डी नामधेयस्य सरलादेवीनाम्याः महेन्द्र रेड्डी नामधेयस्य मदन गोपाल रेड्डी नामधेयस्य सहकुटुम्बस्य श्रीरामगोत्रोद्भवस्य सत्यरमेश नामधेयस्य श्रीलक्ष्मीनाम्याः सहकुटुम्बस्य आरुकुलगोत्रोद्भवस्य चन्द्रमौलि नामधेयस्य श्यामलादेवी नामधेयस्य गुणदीप नामधेयस्य कार्तिक नामधेयस्य नारायणनाम्याः सहकुटुम्बस्य बुग्गुलगोत्रोद्भवस्य दस्तगिर नामधेयस्य सुधाराणि नामधेयस्य गौतम शिवराम नामधेयस्य कार्तिक शिवराम नामधेयस्य बाबू नामधेयस्य शीलमनाम्याः सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य पेरुमालु नामधेयस्य पुल्लमनाम्याः रामचन्द्रराव नामधेयस्य कीर्तिश्रीरूपनाम्याः राजेश्वरनाम्याः श्रीनु नामधेयस्य देविकानाम्याः लोहितानाम्याः मुत्तमनामधेयस्य सहकुटुम्बस्य नारायणगोत्रोद्भवस्य वरप्रसादनामधेयस्य शिरीषानाम्याः अद्विकनामधेयस्य भगत् सिंह नामधेयस्य सहकुटुम्बस्य काशी गोत्रोद्भवस्य महानन्दिनामधेयस्य सुधाराणीनाम्याः अर्चनानाम्याः सहकुटुम्बस्य नाविल्लगोत्रोद्भवस्य साईकृष्णनामधेयस्य भार्गवीनामधेयस्य गुणश्रीनाम्याः दिव्यांशनामधेयस्य सहकुटुम्बस्य श्रींशेट्टिगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य लक्ष्मीप्रसन्ननाम्याः सहकुटुम्बस्य वारदुलगोत्रोद्भवस्य शशिकिरणनामधेयस्य श्यामलानाम्याः सहकुटुम्बस्य वारदुलगोत्रोद्भवस्य श्रुतिनाम्याः सहकुटुम्बस्य पूजनैलगोत्रोद्भवस्य लक्ष्मीचञ्चु नागमल्लेश्वरनामधेयस्य पद्मजनाम्याः सहकुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य रत्नकुमारनामधेयस्य विद्यावतीनाम्याः सहकुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य कृष्णमोहननामधेयस्य ऐश्वर्यनाम्याः सहकुटुम्बस्य मासान्तकुलगोत्रोद्भवस्य साई सन्तोषनामधेयस्य श्रुतिनाम्याः मूर्तिनामधेयस्य सहकुटुम्बस्य मासान्तकुलगोत्रोद्भवस्य वेङ्कटचलपतिनामधेयस्य प्रमीलमनाम्याः सहकुटुम्बस्य पेदपालगोत्रोद्भवस्य राधाकृष्णमूर्तिनामधेयस्य सुशीतनाम्याः सहकुटुम्बस्य
कुमरशेट्लगोत्रोद्भवस्य मल्लिकार्जुनगुप्तनामधेयस्य विशालाक्षनाम्याः सहकुटुम्बस्य कुमरशेट्लगोत्रोद्भवस्य शरण् श्रीहर्षनामधेयस्य ग्रीष्मानाम्याः सहकुटुम्बस्य सानगलब्रह्मस्य गोत्रोद्भवस्य राजशेखराचार्यनामधेयस्य रमादेवीनाम्याः रामशिवसायी आचार्यनामधेयस्य विश्ववर्धन आचार्यनामधेयस्य सुब्बम्मनाम्याः सहकुटुम्बस्य सनातनब्रह्मस्य गोत्रोद्भवस्य मल्लय्य आचार्यनामधेयस्य उमानाम्याः श्रुतिनाम्याः पवित्रनाम्याः लक्ष्मीदेवीनाम्याः अजय आचार्यनामधेयस्य शिवानामधेयस्य सहकुटुम्बस्य परमगोलगोत्रोद्भवस्य ईश्वरीनामधेयस्य स्वातिनामधेयस्य श्रीजारिड्नाम्याः वेंकट विश्वक्सायिरेड्नामधेयस्य सहकुटुम्बस्य कस्तूरिगोत्रोद्भवस्य लक्ष्मीदेवीनाम्याः राजशेखरेड्नामधेयस्य रामतुलसीनाम्याः किरणदीपरेड्नामधेयस्य तन्वितरेड्नाम्याः सहकुटुम्बस्य चिन्तितलगोत्रोद्भवस्य रघुरामिरेड्नामधेयस्य वासन्तिनाम्याः मधुसंहितनाम्याः यशस्वितनाम्याः इन्दिरावतिनाम्याः सहकुटुम्बस्य धनगिरगोत्रोद्भवस्य महेशकुमारेड्नामधेयस्य श्रीलतनाम्याः तन्मयिरेड्नामधेयस्य सहकुटुम्बस्य ऐनकुलगोत्रोद्भवस्य सुब्बारावनामधेयस्य सुधामणिनाम्याः शिववेणुगोपालनामधेयस्य संघवीनाम्याः सहकुटुम्बस्य काश्यपसगोत्रोद्भवस्य वेङ्कटेश्वरप्रसादनामधेयस्य वेङ्कटेश्वरप्रदीपनामधेयस्य साहितीनाम्याः वेङ्कटषण्मुखनाम्याः सायिनामधेयस्य सहकुटुम्बस्य वेण्डिकोलगोत्रोद्भवस्य रामकृष्णनामधेयस्य लतानाम्याः नागसायि भरतनामधेयस्य भावनानाम्याः योग्यकृष्णनामधेयस्य अभिज्ञनाम्याः सहकुटुम्बस्य चागोतिकगोत्रोद्भवस्य हरीशकुमारयादवनामधेयस्य स्नेहानाम्याः सहकुटुम्बस्य विपल्लगोत्रोद्भवस्य श्रीनाथरेड्डिनामधेयस्य ज्योत्स्नारेड्डिनाम्याः सहकुटुम्बस्य कमण्डलगोत्रोद्भवस्य रमेशनामधेयस्य करुणानाम्याः सहकुटुम्बस्य वेवगोत्रोद्भवस्य कार्तिकेयरेड्डिनामधेयस्य नागेश्वरनाम्याः सहकुटुम्बस्य मसिभट्टलगोत्रोद्भवस्य आञ्जनेयरेड्डिनामधेयस्य सुकन्यनाम्याः अञ्जनरेड्डिनाम्याः सहकुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य रमेशबाबुनामधेयस्य श्रीलतनाम्याः सहकुटुम्बस्य पैडिकुलगोत्रोद्भवस्य ज्वालानरसिंहरावनामधेयस्य प्रियानाम्याः सहकुटुम्बस्य इलिलगोत्रोद्भवस्य सूर्यनारायणरेड्डिनामधेयस्य कल्याणिनाम्याः सहकुटुम्बस्य विप्पर्लगोत्रोद्भवस्य वेङ्कटसायि फणिकुमारनामधेयस्य विजयलक्ष्मीनाम्याः वेङ्कटसायि मणिदीपकुमारनामधेयस्य सहकुटुम्बस्य दीशटगोत्रोद्भवस्य वीरभद्रनामधेयस्य वेङ्कटरत्नावलिनाम्याः सहकुटुम्बस्य वशिष्ठगोत्रोद्भवस्य मञ्जुलानाम्याः सहकुटुम्बस्य करपमङ्गलगोत्रोद्भवस्य कोम्मा हरिकृष्णारेड्डिनामधेयस्य अर्चनारेड्डिनाम्याः सहकुटुम्बस्य रेचलगोत्रोद्भवस्य बालाजीरावनामधेयस्य श्रीलक्ष्मीनाम्याः सहकुटुम्बस्य कल्मालगोत्रोद्भवस्य नारायणरेड्डिनामधेयस्य भानुमतीनाम्याः सहकुटुम्बस्य गौतमसगोत्रोद्भवस्य पुट्टूरु आदिनारायणप्रसादनामधेयस्य सुब्बुललितकुमारनाम्याः सहकुटुम्बस्य कुन्दनगोत्रोद्भवस्य उमामहेश्वररेड्डिनामधेयस्य अपर्णकल्याणिनाम्याः सहकुटुम्बस्य काकांशगोत्रोद्भवस्य विजयकुमारनामधेयस्य रेणुनाम्याः सहकुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य वेङ्कटमाधवरावनामधेयस्य इन्दिरनाम्याः माधवरावनामधेयस्य सहकुटुम्बस्य पशुपनेरिगोत्रोद्भवस्य महेशगिरिनामधेयस्य नन्दिनीनाम्याः नन्दिनीनाम्याः सहकुटुम्बस्य वीरगोत्रोद्भवस्य सतीशकुमारनामधेयस्य अनुपमानाम्याः सहकुटुम्बस्य काश्यपसगोत्रोद्भवस्य वेङ्कटरविकुमारनामधेयस्य सुहासिनीनाम्याः रविकुमारनामधेयस्य सहकुटुम्बस्य पुलिपालगोत्रोद्भवस्य साम्बशिवारेड्डिनामधेयस्य श्रीदेवीनाम्याः सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य मूलस्थानं धरणिसायिकुमारनामधेयस्य लीलालिखितानाम्याः सहकुटुम्बस्य काश्यपसगोत्रोद्भवस्य वनिपिण्डप्रकाशं शर्मनामधेयस्य स्वरूपानाम्याः लक्ष्मीचरणनामधेयस्य भव्यमालिकनाम्याः सहकुटुम्बस्य चेन्नुलगोत्रोद्भवस्य तिरुपतिरेड्डिनामधेयस्य चिन्नम्मनाम्याः रमणारेड्डिनामधेयस्य पार्वतम्मनाम्याः रञ्जितरेड्डिनामधेयस्य धरणीनाम्याः सहकुटुम्बस्य काश्यपसगोत्रोद्भवस्य नागराजनामधेयस्य शिवपार्वतीनाम्याः पूज्यश्रीनाम्याः नन्दकिशोरवर्मनामधेयस्य सहकुटुम्बस्य शिवयगोत्रोद्भवस्य नागूनामधेयस्य नागूर्बीनाम्याः आशिनीनाम्याः नजीरानाम्याः सहकुटुम्बस्य पालोलगोत्रोद्भवस्य वेङ्कटरामिरेड्डिनामधेयस्य सरस्वतीनाम्याः सुधाकरेड्डिनामधेयस्य सुजातानाम्याः तेजस्विनीनाम्याः अन्वेषरेड्डिनामधेयस्य सहकुटुम्बस्य वेमुनोलगोत्रोद्भवस्य सिङ्गारेड्डिनामधेयस्य कृष्णारेड्डिनामधेयस्य नल्लम्मनाम्याः सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य प्रणयकुमारनामधेयस्य नागलक्ष्मीनाम्याः सहकुटुम्बस्य
कौन्यसगोत्रोद्भवस्य नागेश्वरशर्मनामधेयस्य श्रीलक्ष्मीनाम्याः नागमनस्विनीनाम्याः सह कुटुम्बस्य काश्यपसगोत्रोद्भवस्य किशोरकुमारनामधेयस्य सुप्रिया सुसरलनामधेयस्य सह कुटुम्बस्य कौन्यसगोत्रोद्भवस्य काशीपति सोममणिशर्मनामधेयस्य फणीन्द्रमणिनाम्याः सह कुटुम्बस्य हरतसगोत्रोद्भवस्य राणी वेङ्कटसुब्रह्मण्यशर्मनामधेयस्य वेङ्कटसुब्बलक्ष्मीनाम्याः सह कुटुम्बस्य वधुरसगोत्रोद्भवस्य यज्ञनारायणशर्मनामधेयस्य कामेश्वरीनाम्याः सह कुटुम्बस्य गुरजालगोत्रोद्भवस्य मार्केशनामधेयस्य सृजनानाम्याः सह कुटुम्बस्य कलिमिगोत्रोद्भवस्य जयरामरेड्डिनामधेयस्य सरस्वतमनाम्याः सह कुटुम्बस्य पालवेलिगोत्रोद्भवस्य सन्नपरेड्डिनामधेयस्य अभिलाषनामधेयस्य हास्यानाम्याः सह कुटुम्बस्य सेपुल्लगोत्रोद्भवस्य पार्थसारथिनामधेयस्य कलावतिनाम्याः लक्ष्मीनाम्याः मौनिकानामधेयस्य सह कुटुम्बस्य विदुरशिगोत्रोद्भवस्य सुरेशनामधेयस्य राज्यलक्ष्मीनाम्याः अक्षतानाम्याः मोदिनीनाम्याः सह कुटुम्बस्य पैडिपालगोत्रोद्भवस्य सीतारामनामधेयस्य वाणीनाम्याः नृपेणसायिनामधेयस्य सह कुटुम्बस्य कश्यपगोत्रोद्भवस्य सीतारामनामधेयस्य वाणीनाम्याः अभिनन्दनपाणिग्राहिनामधेयस्य हैन्दविनाम्याः सह कुटुम्बस्य अरिकलगोत्रोद्भवस्य महानन्दिगारि शिवरामरेड्डिनामधेयस्य भुवनेश्वरीदेवीनाम्याः वेङ्कट शिवगौतमरेड्डिनामधेयस्य हिमजश्रीनाम्याः सह कुटुम्बस्य शाण्डिल्यगोत्रोद्भवस्य सुदर्शननामधेयस्य राम्बायीनामधेयस्य शिरीषानाम्याः शोभानाम्याः रामकुमारनामधेयस्य निश्चलनामधेयस्य सह कुटुम्बस्य अक्षन्तलगोत्रोद्भवस्य तीगलगोपालनामधेयस्य भाग्यलक्ष्मीनाम्याः सह कुटुम्बस्य कौशिकगोत्रोद्भवस्य पार्थसारथिनामधेयस्य सरस्वतीनाम्याः सह कुटुम्बस्य महादेव महर्षिगोत्रोद्भवस्य अव्वारु गौरीनाथनामधेयस्य सरस्वतीनाम्याः गौतमनामधेयस्य पवित्रानाम्याः गुरुनितीक्षनाम्याः गुरुसायिनामधेयस्य सह कुटुम्बस्य गोनोलगोत्रोद्भवस्य श्रीधररेड्डिनामधेयस्य कोटेश्वरीनामधेयस्य साई राघवरेड्डिनामधेयस्य पालरघुवंशीरेड्डिनामधेयस्य लक्ष्मीप्रियाङ्कनाम्याः सह कुटुम्बस्य पेनुगोलगोत्रोद्भवस्य सुरेन्द्रनाथरेड्डिनामधेयस्य ज्योत्स्नानाम्याः मेधानाम्याः प्रणीतरेड्डिनामधेयस्य सह कुटुम्बस्य मेडिगोत्रोद्भवस्य वीरारेड्डिनामधेयस्य स्वर्णानाम्याः विष्णुवर्धनरेड्डिनामधेयस्य वीरानामधेयस्य वीक्षानाम्याः विवेकनामधेयस्य हर्षवर्धनरेड्डिनामधेयस्य सुरेखानाम्याः नयननाम्याः सह कुटुम्बस्य भारद्वाजगोत्रोद्भवस्य रविकुमारनामधेयस्य राहुलनामधेयस्य सह कुटुम्बस्य जम्मिगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य रमादेवीनाम्याः लिखितानाम्याः सायिनामधेयस्य कार्तिकनामधेयस्य सह कुटुम्बस्य पशुपलेगोत्रोद्भवस्य श्रीनाथनामधेयस्य कीर्तिनाम्याः रयतीनाम्याः सह कुटुम्बस्य गोमञ्चगोत्रोद्भवस्य वेङ्कटेश्वरप्रसादनामधेयस्य रमादेवीनाम्याः सह कुटुम्बस्य जनकुलगोत्रोद्भवस्य रोहितनामधेयस्य दिव्यानाम्याः प्रियंशिनाम्याः सह कुटुम्बस्य विन्द्यामरगोत्रोद्भवस्य वेङ्कटरामय्यनामधेयस्य अनुराधिकनाम्याः जाह्नवीनाम्याः सेतु अभिरामनामधेयस्य सह कुटुम्बस्य पत्तिपूलगोत्रोद्भवस्य श्रीनिवासनामधेयस्य ईश्वरचन्द्रिकनाम्याः वेङ्कटगौतमनामधेयस्य कार्तिकनामधेयस्य श्रीप्रवरानाम्याः सह कुटुम्बस्य विष्णुगोत्रोद्भवस्य रविकान्तनामधेयस्य श्रावणदीप्तिनाम्याः सह कुटुम्बस्य उय्यालगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य गीतानाम्याः जयश्रीद्वारकनामधेयस्य साई जाह्नवीनामधेयस्य विनयनामधेयस्य रमादेवीनामधेयाम्याः सह कुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य मल्लिकार्जुननामधेयस्य जयमनाम्याः सत्यनारायणनामधेयस्य सुमित्रमनाम्याः साई कृष्णनामधेयस्य पूजितानाम्याः सुनन्दनामधेयस्य सह कुटुम्बस्य नाबिलगोत्रोद्भवस्य लक्ष्मीनारायणनामधेयस्य सुनीताराणीनाम्याः लक्ष्मीशबरिनाम्याः प्रियानाम्याः प्रणयमणिकण्ठनामधेयस्य सह कुटुम्बस्य पगडिशिलगोत्रोद्भवस्य वेङ्कटविनयनामधेयस्य लावण्यनाम्याः अद्वैतनिर्वाणनामधेयस्य सह कुटुम्बस्य कौशिकसगोत्रोद्भवस्य लक्ष्मी नरसिंहाराव नामधेयस्य
किरण्मयीनाम्याः सहकुटुम्बस्य यलिदण्डगोत्रोद्भवस्य नन्दनचौधरीनामधेयस्य प्रशान्तिनाम्याः ऊर्ध्वचौधरीनामधेयस्य मोक्षितानाम्याः सायीनामधेयस्य मोक्षतसायीनामधेयस्य पार्वतमनाम्याः सहकुटुम्बस्य इक्ष्वाकुलगोत्रोद्भवस्य मुरलीकृष्णनामधेयस्य मल्लेश्वरनाम्याः नाग अत्रिकनामधेयस्य रेहान्सनामधेयस्य सहकुटुम्बस्य शङ्कुपालगोत्रोद्भवस्य वेङ्कटसुब्बय्यनामधेयस्य प्रभर्षिनाम्याः सुप्रियानाम्याः विष्णुप्रियनाम्याः सहकुटुम्बस्य तिरुमलगोत्रोद्भवस्य सुब्रह्मण्यनामधेयस्य सन्ध्यानाम्याः सहकुटुम्बस्य दानालगोत्रोद्भवस्य श्रीनिवासनामधेयस्य नारायणनाम्याः भवेशचौधरीनामधेयस्य साई ऋषिचौधरीनाम्याः सहकुटुम्बस्य सोमनगोत्रोद्भवस्य सत्यनारायणनामधेयस्य भीमेश्वरनाम्याः नागेन्द्ररावनामधेयस्य सुनन्दिनीनाम्याः भव्यश्रीनाम्याः सत्यकार्तिकेयनामधेयस्य सहकुटुम्बस्य जनकुलगोत्रोद्भवस्य बस्वन्तनामधेयस्य सुकन्यनाम्याः इन्नाशिकनाम्याः जयानामधेयस्य सहकुटुम्बस्य नागुल्लगोत्रोद्भवस्य कृष्णानामधेयस्य पद्मानाम्याः दुर्गाबोसबाबुनामधेयस्य चन्द्रनानाम्याः दक्षश्रीनाम्याः सहकुटुम्बस्य मुडिनोलगोत्रोद्भवस्य श्रीनिवासनामधेयस्य शेषमनाम्याः हरिबाबुनामधेयस्य हरिचन्द्रनाम्याः सहकुटुम्बस्य टङ्गुटूरिगोत्रोद्भवस्य तिरुपतिनायुडुनामधेयस्य लक्ष्मीदेवीनाम्याः ओबुलेशुनामधेयस्य तेजस्विनीनामधेयस्य हिमोन्सनामधेयस्य सहकुटुम्बस्य चरुकुनोलगोत्रोद्भवस्य रामारावनामधेयस्य अंजमनाम्याः अनिलकुमारनामधेयस्य धरणीदेवीनामधेयस्य ध्रुवनन्दनामधेयस्य विहारनन्दन् नामधेयस्य सहकुटुम्बस्य मुडिनोलगोत्रोद्भवस्य श्यामकुमारनामधेयस्य सुमतीनाम्याः साई साकेतनामधेयस्य लक्ष्मी वैष्णवीनाम्याः सहकुटुम्बस्य सुदशिलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य पद्मजानाम्याः सुचरितनाम्याः सुधिरानाम्याः सहकुटुम्बस्य कोतनीलगोत्रोद्भवस्य रामचन्द्रय्यनामधेयस्य श्रीदेवम्मनाम्याः पेञ्चलनायुडनामधेयस्य सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य वेङ्कटरमणानामधेयस्य संगवेनाम्याः सूर्यतेजनामधेयस्य सहकुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य शिवसत्यनारायणनामधेयस्य लक्ष्मीनारायणनाम्याः गौतम भव्यश्रीनाम्याः अजय साईनामधेयस्य विजयलक्ष्मीदेवीनाम्याः सहकुटुम्बस्य कौनसगोत्रोद्भवस्य सूर्यनारायणनामधेयस्य जयलक्ष्मीनाम्याः विनयकार्तिकनामधेयस्य सहकुटुम्बस्य कश्यपसगोत्रोद्भवस्य भगवान् नरसिंह श्रीरामनाथमूर्तिनामधेयस्य रमाज्योतिनाम्याः सहकुटुम्बस्य कौन्यसगोत्रोद्भवस्य पुनीतनामधेयस्य होलीनाम्याः अश्विन्नामधेयस्य अय्यन्नामधेयस्य सहकुटुम्बस्य पगिडिपालगोत्रोद्भवस्य रामप्रसादनामधेयस्य सुरेखानाम्याः जशितनामधेयस्य हेत्विकनाम्याः वेङ्कटस्वामिनामधेयस्य रामेश्वरमनाम्याः सुरेशनामधेयस्य अलेख्यानाम्याः वीरांशनामधेयस्य सहकुटुम्बस्य विष्णुगोत्रोद्भवस्य निमिलेयनामधेयस्य लक्ष्मीदेवीनाम्याः रङ्गमुरलीकृष्णनामधेयस्य रङ्गवंशीकृष्णनामधेयस्य रङ्गबालुनामधेयस्य सहकुटुम्बस्य कश्यपऋषिगोत्रोद्भवस्य गंगाधररावनामधेयस्य सहकुटुम्बस्य वसिष्ठगोत्रोद्भवस्य पवनकुमारनामधेयस्य रमादेवीनाम्याः विष्णुतेजनामधेयस्य सहकुटुम्बस्य नन्दिवाहनगोत्रोद्भवस्य शेषनागिरिनामधेयस्य सुलोचनमनाम्याः शिवशंकरनामधेयस्य सुमृतनाम्याः नैनिकारेड्नाम्याः सहकुटुम्बस्य वडित्यगोत्रोद्भवस्य मालोद्यादौ लक्ष्मीनाम्याः साईकुमारनामधेयस्य रजनीदेवांशनाम्याः वीरांशरुद्रानामधेयस्य सूर्यकुमारनामधेयस्य शिरीषानाम्याः सहकुटुम्बस्य राथोड गोत्रोद्भवस्य देवसोत्तुकारनामधेयस्य ललितानाम्याः श्रीकान्तनामधेयस्य सोनीनाम्याः विश्वकान्तनामधेयस्य सहकुटुम्बस्य पण्ड्लवारिगोत्रोद्भवस्य श्रीनिवासरेड्नामधेयस्य परमेश्वरमनाम्याः वेङ्कटमल्लिकार्जुन नामधेयस्य रमादेवीनाम्याः श्रीवैष्णवीनाम्याः साई वेन्नेलनाम्याः सहकुटुम्बस्य कुम्बालगोत्रोद्भवस्य येरवरविकुमारनामधेयस्य हिमबिन्दुनाम्याः प्रणवीनामधेयस्य सहकुटुम्बस्य कपिलमहर्षिगोत्रोद्भवस्य शशिकुमाररावनामधेयस्य लक्ष्मी मंजुलनाम्याः खाद्री शिवानिनाम्याः जयरामारावनामधेयस्य सहकुटुम्बस्य कर्री आउल पगिडिपालगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य वेङ्कटरमणमनाम्याः चन्द्रशेखरनामधेयस्य काशी उमादेवीनाम्याः महेश बाबुनामधेयस्य सौम्यानाम्याः योधारायलनामधेयस्य दनित साईनामधेयस्य तनुश्रीनाम्याः भीमशंकरनामधेयस्य मंजुवारिनाम्याः सहकुटुम्बस्य पोलूरुगोत्रोद्भवस्य वेङ्कटरामय्यनामधेयस्य कृष्णवेणमनाम्याः शिवप्रसादनामधेयस्य अचिन्त्यानाम्याः अनन्यनामधेयस्य
राजशेखरनामधेयस्य सुनीतानाम्याः कार्तिकनामधेयस्य मल्लिकार्जुननामधेयस्य सहकुटुम्बस्य काशीकमण्डलगोत्रोद्भवस्य गज्जाभास्करनामधेयस्य लक्ष्मीदेवीनाम्याः सहकुटुम्बस्य काशीकमण्डलगोत्रोद्भवस्य सुदर्शनगौडनामधेयस्य सुमश्रीनाम्याः सहकुटुम्बस्य गर्गगोत्रोद्भवस्य वेङ्कटरमणीनाम्याः तेजस्वेङ्कटनामधेयस्य श्वेतावेङ्कटनामधेयस्य सहकुटुम्बस्य विपणोलगोत्रोद्भवस्य विजयकुमारनामधेयस्य अनसूयमनाम्न्याः विनोदकुमारनामधेयस्य स्वातिनाम्याः वृषिगारेड्डिनाम्याः गीतारेड्डिनाम्याः विक्रमकुमाररेड्डिनामधेयस्य श्रावणीनाम्याः विहानरेड्डिनामधेयस्य सहकुटुम्बस्य उदगालगोत्रोद्भवस्य दत्तात्रेयनामधेयस्य राधिकानाम्याः अनुष्कानाम्याः नागप्रणविनामधेयस्य लक्ष्मीदेवीनाम्याः सहकुटुम्बस्य कोलुगोत्रोद्भवस्य सरोजम्मनाम्याः चन्द्रशेखरनामधेयस्य यशोदानामधेयस्य विमलानामधेयस्य देवीश्रीनामधेयस्य तनुष्नामधेयस्य हेमन्तकुमारनामधेयस्य राजेश्वरनामधेयस्य ठागूरनामधेयस्य तुलसीनाम्याः सहकुटुम्बस्य वामदेवमहर्षिगोत्रोद्भवस्य वीरभद्ररावनामधेयस्य नागरत्नम्नाम्याः रामकृष्णनामधेयस्य श्रीहरिनामधेयस्य श्रीलक्ष्मीनाम्याः चैत्रानाम्याः सहकुटुम्बस्य बुडङ्कायगोत्रोद्भवस्य वेङ्कटरामिरेड्डिनामधेयस्य श्रीदेवीरेड्डिनामधेयस्य पृथ्विक् रेड्डिनामधेयस्य प्रीतिकारेड्डिनामधेयस्य सहकुटुम्बस्य बुधनकुलगोत्रोद्भवस्य सत्यनारायणनामधेयस्य लक्ष्मीकान्तमनाम्याः ऋत्विक् श्रीरामनामधेयस्य विष्णुवर्धिनीनामधेयस्य इतहाशनामधेयस्य राघवेन्द्रनामधेयस्य श्रावणनामधेयस्य रमेशबाबुनामधेयस्य सवित्रनामधेयस्य सहकुटुम्बस्य शनिशट्लगोत्रोद्भवस्य अमरनाथनामधेयस्य नन्दितकुमारीनाम्याः सहकुटुम्बस्य वेपकायगोत्रोद्भवस्य नागरेड्डिनामधेयस्य वेङ्कटसुब्बम्मनाम्याः श्री साईनाथरेड्डिनामधेयस्य श्री साईचरन्नामधेयस्य सहकुटुम्बस्य वेपकायगोत्रोद्भवस्य ईश्वरेड्डिनामधेयस्य नरसम्मनाम्याः शिवशङ्करेड्डिनामधेयस्य रेणुकादेवीनाम्याः महेश्वरेड्डिनामधेयस्य सहकुटुम्बस्य गोत्रोद्भवस्य महालक्ष्मीनाम्याः सहकुटुम्बस्य निल्लुट्लगोत्रोद्भवस्य रजनीकान्त चौधरीनामधेयस्य शिरीशनाम्याः सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य शिवभास्करनामधेयस्य यामिनी सौन्दर्यनाम्याः रुष्मितानाम्याः वेङ्कटसायिनामधेयस्य मिथुल वेङ्कटसायिनामधेयस्य सहकुटुम्बस्य कुमरणिगोत्रोद्भवस्य हनुमन्तरावनामधेयस्य रमादेवीनाम्याः बोट्लपाटि विजयकुमारनामधेयस्य विजयपावलिनाम्याः सहकुटुम्बस्य अर्थसगोत्रोद्भवस्य रविकुमार शर्मनामधेयस्य राधिकानामधेयस्य संतोषिनाम्याः सत्यनारायणशर्मनामधेयस्य हर्षिणीनाम्याः साई श्रीकर शर्मनामधेयस्य सहकुटुम्बस्य अरेपुल्लगोत्रोद्भवस्य दुर्गामहेश्वरीनामधेयस्य लक्ष्मीदेवीनाम्याः श्रीनाथरेड्डिनामधेयस्य लक्ष्मीविनयनामधेयस्य वेदर्शितरेड्डिनामधेयस्य सहकुटुम्बस्य ग्रन्थशिलगोत्रोद्भवस्य अनंत अनिलकुमारनामधेयस्य स्रवन्तीनाम्याः ज्योत्स्नानाम्याः सहकुटुम्बस्य वेम्पलङ्कं गोत्रोद्भवस्य महेश्वरीनामधेयस्य रागिणीनाम्याः हेमन्तनामधेयस्य हिमश्रीनाम्याः नारायणनामधेयस्य जगदीश्वरीनामधेयस्य अनुषनामधेयस्य सहकुटुम्बस्य चिलकलगोत्रोद्भवस्य शेषिरीनामधेयस्य सरोजमनाम्याः सहकुटुम्बस्य बुधनकुलगोत्रोद्भवस्य मुरलीनामधेयस्य हरिप्रियनामधेयनाम्याः सहकुटुम्बस्य शिवगोत्रोद्भवस्य पुरुषोत्तमरेड्डिनामधेयस्य श्वेतानाम्याः ऋषितरेड्डिनामधेयस्य सहकुटुम्बस्य आरिकिल्लगोत्रोद्भवस्य वेङ्कटप्रसादरेड्डिनामधेयस्य राधानाम्याः वेङ्कटहेतिकनाम्याः सहकुटुम्बस्य गण्टिलगोत्रोद्भवस्य कुरवनारायणनामधेयस्य जयलक्ष्मीनाम्याः वेणुगोपालनामधेयस्य कृष्णकुमारनामधेयस्य सोनीनाम्याः सीतारामनामधेयस्य माधवीनाम्याः मणिदीपनामधेयस्य हिमांशुनामधेयस्य गोवर्धननामधेयस्य श्रीलक्ष्मीनाम्याः महावीरनामधेयस्य सहकुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य प्रक्की श्रीवत्सगोत्रोद्भवस्य प्रक्की वेङ्कट रविकुमारनामधेयस्य माधवीनाम्याः रमण आदित्यनामधेयस्य श्रावणीनाम्याः सहकुटुम्बस्य पुलिगोर्लगोत्रोद्भवस्य बण्डारु बालकृष्णनामधेयस्य माधवीनाम्याः गायत्रीनाम्याः हारिकानाम्याः सहकुटुम्बस्य उत्तमल्लगोत्रोद्भवस्य काटमरेड्डी प्रसाद रेड्डिनामधेयस्य
प्रसन्नलक्ष्मीदेवीनाम्याः हर्षवर्धनरेड्डिनामधेयस्य सहकुटुम्बस्य सम्पूर्णक्षेमस्थैर्यधैर्यविजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं निरन्तरं धर्मार्थकाम्यमोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थं मनोवाञ्छाफलसिद्ध्यर्थम् इष्टकाम्यार्थफलसिद्ध्यर्थं धनकनकवस्तुवाहनसमृद्धिद्वारा श्रीगङ्गाकामेश्वरसहित महानन्दीश्वरस्वामी अनुग्रहसिद्ध्यर्थेन समस्तधर्मकार्याचरणसिद्ध्यर्थेन कार्तीकमास पुण्यसमये श्रीगङ्गाकामेश्वरी सहित श्री महानन्दीश्वरस्वामी परिपूर्णता अनुग्रहसिद्ध्यर्थेन श्रीगङ्गाकामेश्वरी सहित महानन्दीश्वरस्वामी प्रीत्यर्थेन कार्तीकमास पुण्यसमये प्रातःकाल रुद्राभिषेकं करिष्ये।